नामलिङ्गानुशासनं नाम अमरकोशः। प्रथमकाण्डम्। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रियै चामृताय च। समाहृत्यान्यतन्त्राणि संक्षिप्तैः प्रतिसंस्कृतैः सम्पूर्णमुच्यते वर्गैः नामलिङ्गानुशासनम्। प्रायशो रूपभेदेन साहचर्याच्च कुत्रचित् स्त्रीपुन्नपुंसकम् ज्ञेयम् तद्विशेषविधेः क्वचित्। भेदाख्यानाय न द्वन्द्वः नैकशेषो न सङ्करः। कृतोऽत्र भिन्नलिङ्गानाम् अनुक्तानाम् क्रमादृते त्रिलिङ्ग्यान् त्रिष्विति पदम् मिथुने तु द्वयोरिति। निषिद्धलिङ्गम् शेषार्थम् त्वन्ताथादि न पूर्वभाक्। अथ स्वर्गवर्गः। स्वरव्ययम् स्वर्गनाकत्रिदिवत्रिदशालयाः सुरलोकोऽद्यो दिवौ द्वे स्त्रियाम् क्लीबे त्रिविष्टपम्। अमरा निर्जरा देवाः त्रिदशा विबुधाः सुराः सुपर्वाणः सुमनसः त्रिदिवेशादिवौकसः। आदितेयादिविशदः लेखा अदितिनन्दनाः आदित्यार्भवो स्वप्नाः अमर्त्या अमृतान्धसः। बर्हिर्मुखाः क्रतुभुजः गीर्वाणा दानवारयः। वृन्दारका दैवतानि पुंसि वा देवता स्त्रियाम्। आदित्यविश्ववसवः तुषिता भास्वरानिलाः। महाराजिकसाध्याश्च रुद्राश्च गणदेवताः। विद्याधराप्सरो यक्षरक्षो गन्धर्वकिन्नराः। पिशाचो गुह्यकः सिद्धः भूतोमी देवयोनयः। असुरा दैत्यदैतेय दनुजेन्द्रारिदानवाः। शुक्रशिष्यादितिसुताः पूर्वदेवाः सुरद्विषः। सर्वज्ञः सुकदो बुद्धः धर्मराजस्तथागतः। समन्तभद्रो भगवान् मारजिल्लोकजिज्जिनः। षडभिज्ञो दशबलः अद्वयवादी विनायकः। मुनीन्द्रः श्रीघनः शास्ता मुनिः शाक्यमुनिस्तुयः। सशाक्यसिंहः सर्वार्थसिद्धः शौद्धोदनिश्च सः। गौतमश्चार्कबन्धुश्च मायादेवी सुतश्च सः। ब्रह्मात्मभूः सुरज्येष्ठः परमेष्ठी पितामहः। हिरण्यगर्भो लोकेशः स्वयम्भूश्चतुराननः। धाताब्जयो निर्द्रुहिणः विरिञ्चिः कमलासनः। स्रष्टा प्रजापतिर्वेधाः विधाता विश्वसृट्विधिः। नाभिजन्माण्डजः पूर्वः निधनः कमलोद्भवः। सदानन्दो रजोमूर्तिः सत्यकोऽहंसवाहनः। विष्णुर्नारायणः कृष्णः वैकुण्ठो विष्टरश्रवाः। दामोदरो हृषीकेशः केशवो माधवः स्वभूः। दैत्यारिः पुण्डरीकाक्षः गोविन्दो गरुडध्वजः। पीताम्बरोच्युतः शार्ङ्गी विश्वक्सेनो जनार्दनः। उपेन्द्र इन्द्रावरजः चक्रपाणिश्चतुर्भुजः। पद्मनाभो मधुरिपुः वासुदेवस्त्रिविक्रमः।
देवकीनन्दनः शौरिः श्रीपतिः पुरुषोत्तमः वनमाली बलिध्वंसी कंसारातिरथोक्षजः विश्वम्भरः कैटभजित् विधुः श्रीवत्सलाञ्छनः पुराणपुरुषो यज्ञपुरुषः नरकान्तकः जलशायी विश्वरूपः मुकुन्दो मुरमर्दनः वसुदेवोऽस्य जनकः स एवानकदुन्दुभिः बलभद्रः प्रलम्बघ्नः बलदेवोच्युताग्रजः रेवतीरमणो रामः कामपालो हलायुधः नीलाम्बरो रौहिणेयः तालाङ्को मुसलीहली सङ्कर्षणः सीरपाणिः कालिन्दीभेदनो बलः मदनो मन्मथो मारः प्रद्युम्नो मीनकेतनः कन्दर्पो दर्पकोऽनङ्गः कामः पञ्चशरस्मरः शम्बरारिर्मनसिजः कुसुमेषु रनन्यजः पुष्पधन्वा रतिपतिः मकरध्वज आत्मभूः अरविन्दमशोकम् च चूतम् च नवमल्लिका नीलोत्पलम् च पञ्चैते पञ्चबाणस्य सायकाः उन्मादनस्तापनश्च शोषणस्तम्भनस्तथा सम्मोहनश्च कामस्य पञ्चबाणाः प्रकीर्तिताः ब्रह्मसूर्विश्वकेतुः स्यात् अनिरुद्ध उषापतिः लक्ष्मीः पद्मालया पद्मा कमला श्रीर्हरिप्रिया इन्दिरा लोकमाता मा क्षीरोदतनया रमा भार्गवी लोकजननी क्षीरसागरकन्यका शङ्खो लक्ष्मीपतेः पाञ्चजन्यश्चक्रम् सुदर्शनम् कौमोदकी गदा खड्गः नन्दकः कौस्तुभो मणिः चापः शार्ङ्गम् मुरारेस्तु श्रीवत्सो लाञ्छनम् स्मृतम् अश्वाश्च शैव्यसुग्रीवमेघपुष्पबलाहकाः सारथिर्दारुको मन्त्री ह्युद्धवश्चानुजो गदः गरुत्मान् गरुडस्तार्क्ष्यः वैनतेयः खगेश्वरः नागान्तको विष्णुरथः सुपर्णः पन्नगाशनः शम्भुरीशः पशुपतिः शिवः शूली महेश्वरः ईश्वरः शर्व ईशानः शङ्करश्चन्द्रशेखरः भूतेशः खण्डपरशुः गिरीशो गिरिशो मृडः मृत्युञ्जयः कृत्तिवासाः पिनाकी प्रमथाधिपः उग्रः कपर्दी श्रीकण्ठः शितिकण्ठः कपालभृत् वामदेवो महादेवः विरूपाक्षस्त्रिलोचनः कृशानुरेताः सर्वज्ञः धूर्जटिर्नीललोहितः हरस्मरहरो भर्गः त्र्यम्बकस्त्रिपुरान्तकः गङ्गाधरोऽन्धकरिपुः क्रतुध्वंसी वृषध्वजः व्योमकेशो भवो भीमः स्थाणुरुद्र उमापतिः अहिर्बुद्ध्योऽष्टमूर्तिश्च गजारिश्च महानटः कपर्दोऽस्य जटाजूटः पिनाको जगवन्धनुः प्रमथास्युः पारिषदाः ब्राह्मीत्याद्यास्तु मातरः ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही च तथेन्द्राणी चामुण्डा सप्तमातरः विभूतिर्भूतिरैश्वर्यम् अणिमादिकमष्टधा अणिमा महिमा चैव
गरिमा लघिमा तथा प्राप्तिः प्राकाम्यमीशित्वम् वशित्वम् चाष्टसिद्धयः उमा कात्यायनी गौरी काली हैमवतीश्वरी शिवा भवानी रुद्राणी शर्वाणी सर्वमङ्गला अपर्णा पार्वती दुर्गा मृडानी चण्डिकाम्बिका आर्या दाक्षायणी चैव गिरिजा मेनकात्मजा कर्ममोटी तु चामुण्डा चर्ममुण्डा तु चर्चिका विनायको विघ्नराजद्वैमातुरगणाधिपाः अप्येकदन्तहेरम्बलम्बोदरगजाननाः कार्तिकेयो महासेनः शरजन्माषडाननः पार्वतीनन्दनस्कन्दः सेनानीरग्निभूर्गुहः बाहुलेयस्तारकजित् विशाखः शिखिवाहनः षाण्मातुरः शक्तिधरः कुमारः क्रौञ्चदारणः शृङ्गीभृङ्गीरिटिस्तुण्डी नन्दिको नन्दिकेश्वरः इन्द्रो मरुत्वान्मघवा बिडौजाः पाकशासनः वृद्धश्रवाः सुनासीरः पुरुहूतः पुरन्दरः जिष्णुर्लेखर्षभः शक्रः शतमन्युर्दिवस्पतिः सुत्रामागोत्रभिद्वज्री वासवो वृत्रः वृषा वास्तोष्पतिः सुरपतिः बलारातिः शचीपतिः जम्भभेदी हरिहयः स्वाराण्णमुचिसूदनः सङ्क्रन्दनो दुश्च्यवनः तुराषाण्मेघवाहनः आखण्डलः सहस्राक्षः ऋभुक्षास्तस्य तु प्रिया पुलोमजा शचीन्द्राणी नगरी त्वमरावती हय उच्चैश्रवासूतः मातलिर्नन्दनम् वनम् स्यात्प्रासादो वैजयन्तः जयन्तः पाकशासनिः ऐरावतो भ्रमातङ्गैरावणाभ्रमुवल्लभाः ह्रादिनी वज्रमस्त्री स्यात् कुलिशम्भिदुरम् पविः शतकोटिस्वरुः शम्बः दम्भोलिरसनिर्द्वयोः व्योमयानम् विमानोऽस्त्री नारदाद्यासुरर्षयः स्यात्सुधर्मा देवसभा पीयूषममृतम् सुधा मन्दाकिनी वियद्गङ्गा स्वर्णदी सुरदीर्घिका मेरुः सुमेरुर्हेमाद्रिः रत्नसानुः सुरालयः पञ्चैते देवतरवः मन्दारः पारिजातकः सन्तानः कल्पवृक्षश्च पुंसि वा हरिचन्दनम् सनत्कुमारो वैधात्रः स्वर्वैद्यावश्विनीसुतौ नासत्यावश्विनौ दस्रौ आश्विनेयौ च तावुभौ स्त्रियाम् बहुष्वप्सरसः स्वर्वेश्या उर्वशीमुखाः घृताची मेनकारम्भा उर्वशी च तिलोत्तमा सुकेशी मञ्जुघोषाद्याः कथ्यन्तेऽप्सरसो बुधैः हाहाहूहूश्चैव माद्याः गन्धर्वास्त्रिदिवौकसाम् अग्निर्वैश्वानरो वह्निः वीतिहोत्रो धनञ्जयः कृपीटयो निर्ज्वलनः जातवेदास्तनूनपात् बर्हिः शुष्मा कृष्णवर्त्मा शोचिष्केश उषर्बुधः आश्रयाशो बृहद्भानुः कृशानुः पावको नलः रोहिताश्वो वायुसखः शिखावानाशुषुक्षणिः
हिरण्यरेताहुतभुक् दहनो हप्यवाहनः सप्तार्चिर्दमुनाः शुक्रः चित्रभानुर्विभावसुः शुचिरपित्तमौर्वस्तु बाडवो बडवानलः वह्नेर्द्वयोर्ज्वालकीलौ अर्चिर्हेतिः शिखा स्त्रियाम् त्रिषु स्फुलिङ्गोऽग्निकणः सन्तापः सञ्ज्वरः समौ उल्कास्यान्निर्गतज्वाला भूतिर्भसितभस्मनी क्षारो रक्षा च दावस्तु दवो वनहुताशनः धर्मराजः पितृपतिः समवर्ती परेतराट् कृतान्तो यमुना भ्राता शमनो यमराट् यमः कालो दण्डधरः श्राद्धदेवो वैवस्वतोऽन्तकः राक्षसः कौणपः क्रव्यात् क्रव्यादोऽस्रप आशरः रात्रिञ्चरो रात्रिचरः कर्पूरो निकषात्मजः यातु धानः पुण्यजनः नैरृतो यातु रक्षसी प्रचेता वरुणः पाशी यादसाम् पतिरपतिः श्वसनस्पर्शनो वायुः मातरिश्वासदा गतिः पृषदश्वो गन्धवहः गन्धवाहानिलाशुगाः समीरमारुतमरुज्जगत्प्राणसमीरणाः नभस्वद्वातपवनपवमानप्रभञ्जनाः प्रकम्पनो महावातः झञ्झावातः सवृष्टिकः प्राणोपानः समानश्च उदानव्यानौ च वायवः हृदि प्राणो गुदेपानः समानो नाभिमण्डले उदानः कण्ठदेशे स्यात् व्यानः सर्वशरीरगः शरीरस्था इमे रंहः तरसीतुरयस्यदः जवोध शीघ्रम् त्वरितम् लघुक्षिप्रमरम् द्रुतम् सत्वरम् चपलम् तूर्णम् अविलम्बितमाशु च सतता नारता श्रान्तसन्तता विरता निशम् नित्यानवरताजस्रमप्यथातिशयोभरः अतिवेलभृशात्यर्थातिमात्रोद्गाढनिर्भरम् तीव्रैकान्तनितान्तानि गाढबाढदृढानि च क्लीबे शीघ्राद्यसत्त्वे स्यात् त्रिष्वेषाम् सत्त्वगामि यत् कुबेरस्त्र्यम्बकसखः यक्षराट् गुह्यकेश्वरः मनुष्यधर्माधनदः राजराजो धनाधिपः किन्नरेशो वैश्रवणः पौलस्त्यो नरवाहनः यक्षैकपिङ्गैलविलश्रीदपुण्यजनेश्वराः अस्योद्यानम् चैत्ररथम् पुत्रस्तु नलकूबरः कैलासस्थानमलका पूर्विमानम् तु पुष्पकम् स्यात् किन्नरः किम् पुरुषः तुरङ्गवदनो मयुः निधिर्नाशेवधिर्भेदाः पद्मशङ्खादयो निधेः महापद्मश्च पद्मश्च शङ्खो मकरकच्छपौ मुकुन्दकुन्दनीलाश्च खर्वश्च निधयो नवा इति स्वर्गवर्गः। अथ व्योमवर्गः। द्योदिवौ द्वे स्त्रियामभ्रम् व्योमपुष्करमम्बरम् नभोऽन्तरिक्षम् गगनम् अनन्तम् सुरवर्त्मखम् वियद्विष्णुपदम् वातु पुंस्याकाशविहायसी विहायसोऽपि नाकोऽपि द्युरपि स्यात्तदव्ययम् तारापथोऽन्तरिक्षम् च मेघाध्वा च महाबिलम्
विहायाशकुने पुंसि गगने पुन्नपुंसकम् इति व्योमवर्गः। अथ दिग्वर्गः। दिशस्तु ककुभः काष्ठा आशाश्च हरितश्च ताः प्राच्यवाची प्रतीच्यस्ताः पूर्वदक्षिणपश्चिमाः उत्तरादिगुदीची स्यात् दिश्यन्तु त्रिषु दिग्भवे। अवाग्भवमवाचीनम् उदीचीनमुदग्भवम् प्रत्यग्भवम् प्रतीचीनम् प्राचीनम् प्राग्भवम् त्रिषु। इन्द्रो वह्निः पितृपतिः नैरृतो वरुणो मरुत् कुबेर ईशः पतयः पूर्वादीनाम् दिशाम् क्रमात्। रविः शुक्रो महीसूनुः स्वद्भानुर्भानुजो विधुः बुधो बृहस्पतिश्चेति दिशाम् चैव तथा ग्रहाः। ऐरावतः पुण्डरीकः वामनः कुमुदोऽञ्जनः पुष्पदन्तः सार्वभौमः सुप्रतीकश्च दिग्गजाः करिण्यो भ्रमुकपिला पिङ्गलानुपमाः क्रमात्। ताम्रकर्णी शुभ्रदन्ती चाङ्गना चाञ्जनावती क्लीबाव्ययम् त्वपदिशम् दिशोर्मध्ये विदिक्स्त्रियाम् अभ्यन्तरम् त्वन्तरालम् चक्रवालम् तु मण्डलम्। अभ्रम् मेघो वारिवाहः स्तनयित्नुर्बलाहकः धाराधरो जलधरः तडित्वान् वारिदोऽम्बुभृत् घनजीमूतमुदिरजलमुग्धूमयोनयः। कादम्बिनी मेघमाला त्रिषु मेघभवेभ्रियम् स्तनितम् गर्जितम् मेघनिर्घोषे रसितादि च। शम्पाशतः ह्रदाः क्रादिन्यैरावत्यः क्षणप्रभा तडित्सौदामनी विद्युच्चञ्चला चपला अपि स्फूर्त्यथुर्वज्रनिर्घोषः मेघज्योतिरिरम्मदः। इन्द्रायुधम् शक्रधनुः तदेव ऋजुरोहितम् वृष्टिर्वर्षम् तद्विघाते अवग्राहावग्रहौ समौ धारासम्पात आसारः शीकरोऽम्बुकणा स्मृताः वर्षोपलस्तु करका मेघच्छन्नेह्नि दुर्दिनम् अन्तर्धाव्यवधा पुंसि त्वन्तर्भिरपवारणम् अपिधानतिरोधानपिधानाच्छादनानि च। हिमांशुश्चन्द्रमाश्चन्द्रः इन्दुः कुमुदबान्धवः विधुः सुधांशुः शुभ्रांशुः ओषधीशो निशापतिः अब्जो जैवात्रिकः सोमः ग्लौर्मृगाङ्कः कलानिधिः द्विजराजः शशधरः नक्षत्रेशः क्षपाकरः कलातु षोडशो भागः बिम्बोऽस्त्रीमण्डलम् त्रिषु भित्तम् शकलखण्डे वा पुंस्यर्धोऽर्धम् समेम् शके चन्द्रिका कौमुदी ज्योत्स्ना प्रसादस्तु प्रसन्नदा कलङ्काङ्कौलाञ्छनम् च चिह्नम् लक्ष्म च लक्षणम् सुषमा परमा शोभा शोभाकान्तिर्द्युतिच्छविः अवश्यायस्तु नीहारः तुषारस्तु हिनम् हिमम् प्रालेयम् मिहिका चाथ हिमानी हिमसंहतिः शीतम् गुणे तद्वदर्थाः सुषीमः शिशिरो जडः तुषारः शीतलः शीतः हिमः सप्तान्यलिङ्गकाः ध्रुव औत्तानपादि स्यात् अगस्त्यः कुम्भसम्भवः मैत्रावरुणिरस्यैव लोपामुद्रासधर्मिणी
नक्षत्रमृक्षम्भन्तारा तारकाप्युडुवा स्त्रियाम् दाक्षायण्योऽश्विनीत्यादितारा अश्वयुगश्विनी राधा विशाखा पुष्येतु सिद्ध्यतिष्यौ श्रविष्ठया समाधनिष्ठा स्युः प्रोष्ठपदा भाद्रपदा स्त्रियः मृगशीर्षम् मृगशिरः तस्मिन्नेवाग्रहायणी इल्वलास्तच्छिरो देशे तारका निवसन्ति याः बृहस्पतिः सुराचार्यः गीर्पतिर्धिषणो गुरुः जीव आङ्गिरसो वाचस्पतिश्चित्रशिखण्डिजः शुक्रो दैत्यगुरुः काव्यः उशना भार्गवः कविः अङ्गारकः कुजो भौमः लोहिताङ्गो महीसुतः रौहिणेयो बुधः सौम्यः समौ सौरिशनैश्चरौ तमस्तु राहुः स्वर्भानुः सैंहिकेयो विधुन्तुदः सप्तर्षयो मरीच्यत्रिमुखाश्चित्रशिखण्डिनः राशीनामुदयो लग्नम् ते तु मेषवृषादयः सूरसूर्यार्यमादित्यद्वादशात्मदिवाकराः भास्कराः स्करब्रध्नप्रभाकरद्विभाकराः भास्वद्विवस्वत्सप्ताश्वहरिदश्वोष्णरश्मयः विकर्तनार्कमार्तण्डमिहिरारुणपूषणः द्युमणिस्तरणिर्मित्रः चित्रभानुर्विरोचनः विभावसुर्ग्रहपतिः त्विषाम् पतिरहर्पतिः भानुर्हंसः सहस्रांशुः तपनः सविता रविः पद्माक्षस्तेजसाम् राशिः छायानाथस्तमिस्रः कर्मसाक्षी जगच्चक्षुः लोकबन्धुस्त्रयीतनुः प्रद्योतनो दिनमणिः खद्योतो लोकबान्धवः इनो भगो धामनिधिः चांशुमाल्यब्जिनीपतिः माठरः पिङ्गलो दण्डः चण्डांशोः पारिपार्श्वकाः सूरसूतोरुणो नूरुः काश्यपिर्गरुडाग्रजः परिवेशस्तु परिधिः उपसूर्यकमण्डले किरणोऽस्रमयूखांशु गभस्तिघृणिरश्मयः भानुः करो मरीचिस्त्रीपुंसयोर्दीधितिस्त्रियाम् स्युः प्रभारुग्रुचिस्त्विड्भाभाश्च रोचिः शोचिरुभे क्लीबे प्रकाशोद्योत आतपः कोष्णम् गवोष्णम् मन्दोष्णम् कदुष्णम् त्रिषु तद्वति तिग्मम् तीक्ष्णम् खरम् तद्वत् मृगतृष्णा मरीचिका इति दिग्वर्गः। अथ कालवर्गः। कालोदिष्टोऽप्यनेहापि समयोऽप्यथ पक्षतिः प्रतिपद्वे इमे स्त्रीत्वे तदाद्यास्तिथयो द्वयोः घस्रो दिनाहनीवातु क्लीबे दिवसवासरौ प्रत्यूषोऽहर्मुखम् कल्यम् उषः प्रत्युषसी अपि व्युष्टम् विभातम् द्वे क्लीबे पुंसि गोसर्ग इष्यते प्रभातम् च दिनान्ते तु सायम् सन्ध्या पितृप्रसूः प्राह्णापराह्णमध्याह्नाः त्रिसन्ध्यमथ शर्वरी निशा निशीथिनी रात्रिः त्रियामाक्षणदाक्षपा विभावरी तमस्विन्यौ रजनीयामिनी तमी तमिस्रा तामसी रात्रिः ज्योत्स्नी चन्द्रिकयान्विता आगामि वर्तमानाः
युक्तायाम् निशिपक्षिणी गणरात्रम् निशावह्व्यः प्रदोषो रजनीमुखम् अर्धरात्रनिशीथौ द्वौ दौयामप्रहरौ समौ सपर्वसन्धिः प्रतिपत् पञ्चदश्योर्यदन्तरम् पक्षान्तौ पञ्चदश्यौ द्वे पौर्णमासी तु पूर्णिमा कलाहीने सानुमतिः पूर्णेराका निशाकरे अमावास्या त्वमावस्या दर्शः सूर्येन्दुसङ्गमः सा दृष्टेन्दुः सिनीवाली सा नष्टेन्दुकलाकुहूः उपरागो ग्रहो राहुग्रस्ते त्विन्दौ च पूष्णि च सोपप्लवोपरक्तौ द्वौ अग्न्युत्पात उपाहितः एकयोक्त्या पुष्पवन्तौ दिवाकरनिशाकरौ 18 निमेषास्तु काष्ठात्रिंशत्तु ताः कला तास्तु 30 क्षणस्ते तु मुहूर्तो 12 ते तु 30 अहोरात्रः पक्षस्ते 15 च पक्षौ पूर्वापरौ शुक्लकृष्णौ मासस्तु तावुभौ द्वौ मार्गादिमासौ स्यात् ऋतुस्तैरयनम् 3 अयने 2 गतिरुदक दक्षिणार्कस्य वत्सरः समरात्रिन्दिवे काले विषुवद्विषुवम् च तत् पुष्ययुक्ता पौर्णमासी पौषीमासे तु यत्र सा नाम्ना स पौषो माघाद्याः चैवमेकादशा परे मार्गशीर्षे सहामार्गः आग्रहायणिकश्च सः पौषे तैषसहस्यौ द्वौ तपामाघेऽथ फाल्गुने स्यात्तपस्यः फाल्गुनिकः स्याच्चैत्रे चैत्रिको मधुः वैशाखे माधवो राधः ज्येष्ठे शुक्रः शुचिस्त्वयम् आषाढे श्रावणे तु स्यात् नभाश्रावणिकश्च सः स्युर्नभस्यः प्रौष्ठपदभाद्रभाद्रपदाः समाः स्यादाश्विन इषोऽप्याश्वयुजोऽपि स्यात्तु कार्तिके बाहुलोर्जौ कार्तिकिकः हेमन्तः शिशिरो स्त्रियाम् वसन्ते पुष्पसमयः सुरभिर्ग्रीष्म ऊष्मकः निदाघ उष्णोपगमः उष्ण ऊष्मागमस्तपः स्त्रियाम् प्रावृट्स्त्रियाम् भूम्नि वर्षा अथ शरत्स्त्रियाम् षडमीऋतवः पुंसि मार्गादीनाम् युगैः क्रमात् संवत्सरो वत्सरोऽब्धः हायनो स्त्रीशरत्समाः मासेन स्यादहोरात्रः पैत्रो वर्षेण दैवतः दैवे युगसहस्रे 2 ब्राह्मः कल्पौ तु तौ नृणाम् मन्वन्तरम् तु दिव्यानाम् युगानामेकसप्ततिः संवर्तः प्रलयः कल्पः क्षयः कल्पान्त इत्यपि अस्त्रीपङ्कम् पुमान् पाप्मा पापम् किल्बिषकल्मषम् कलुषम् वृजिनैनोघम् अंहो दुरितदुष्कृतम् स्याद्धर्ममस्त्रियाम् पुण्यश्रेयसी सुकृतम् वृषः मुत्प्रीतिः प्रमदो हर्षः प्रमोदामोदसम्मदाः स्यादानन्दधुरानन्दः शर्मसातसुखानि च श्वश्रेयसम् शिवम् भद्रम् कल्याणम् मङ्गलम् शुभम् भावुकम् भविकम् भव्यम् कुशलम् क्षेममस्त्रियाम् शस्तम् चाथ 3 द्रव्ये पापम् पुण्यम् सुखादि च
मतल्लिकामचर्चिका प्रकाण्डमुद्धतल्लजौ प्रशस्तवाचकान्यमून्ययः शुभावहो विधिः दैवं दिष्टं भागधेयं भाग्यं स्त्रीनियतिर्विधिः हेतुर्नाकारणं बीजं निदानं त्वादिकारणं क्षेत्रज्ञ आत्मा पुरुषः प्रधानं प्रकृतिस्त्रियां विशेषः कालिकोऽवस्था गुणाः सत्त्वं रजस्तमः जनुर्जननजन्मानि जनिरुत्पत्तिरुद्भवः प्राणी तु चेतनो जन्मी जन्तुजन्युशरीरिणः जातिर्जातं च सामान्यं व्यक्तिस्तु पृथगात्मता चित्तं तु चेतो हृदयं स्वान्तं हृन्मानसं मनः इति कालवर्गः। अथ धीवर्गः बुद्धिर्मनीषाधिषणा धीः प्रज्ञाशेमुषी मतिः प्रेक्षोपलब्धिश्चित्संवित् प्रतिपज्ञप्तिचेतनाः धीर्धारणावती मेधा संकल्पः कर्ममानसम् अवधानं समाधानं प्रणिधानं तथैव च चित्ता भोगो मनस्कारः चर्चा संख्या विचारणा विमर्शो भावना चैव वासना च निगद्यते अध्याहारस्तर्क ऊहः विचिकित्सा तु संशयः सन्देहद्वापरौ चाथ समौ निर्णयनिश्चयौ मिथ्यादृष्टिर्नास्तिकता व्यापादो द्रोहचिन्तनं समौ सिद्धान्तराद्धान्तौ भ्रान्तिर्मिथ्यामतिर्भ्रमः संविदागोः प्रतिज्ञानं नियमाश्रवसंश्रवाः अङ्गीकाराभ्युपगमप्रतिश्रवसमाधयः मोक्षे धीर्ज्ञानमन्यत्र विज्ञानं शिल्पशास्त्रयोः मुक्तिः कैवल्यनिर्वाणश्रेयो निःश्रेयसामृतम् मोक्षोपवर्गोऽथा ज्ञानम् अविद्याहं मतिस्त्रियां रूपं शब्दो गन्धरसः स्पर्शाश्च विषया अमी गोचरा इन्द्रियार्थाश्च हृषीकं विषयीन्द्रियम् कर्मेन्द्रियं तु पायिवादि मनोनेत्रादिधीन्द्रियम् तुवरस्तु कषायोस्त्री मधुरो लवणः कटुः तिक्तोऽम्लश्च रसाः पुंसि तद्वत्सु षडमीत्रिषु विमर्दोत्थे परिमलः गन्धे जनमनोहरे आमोदः सोऽतिनिर्हारी वाच्यलिङ्गत्वमागुणात् समाकर्षी तु निर्हारी सुरभिर्घ्राणतर्पणः इष्टगन्धः सुगन्धिः स्यात् आमोदी मुखवासनः पूतिगन्धस्तु दुर्गन्धः विस्रं स्यादामगन्धियत् शुक्लशुभ्रशुचिश्वेतविशदश्येतपाण्डराः अवदातस्सितो गौरः वलक्षोधवलोऽर्जुनः हरिणः पाण्डुरः पाण्डुः ईषत्पाण्डुस्तु धूसरः कृष्णे नीलासितश्यामकालश्यामलमेचकाः पीतो गौरो हरिद्राभः पालाशो हरितो हरित् लोहितो रोहितो रक्तः शोणः कोकनदच्छविः अव्यक्तरागस्त्वरुणः श्वेतरक्तस्तु पाटलः श्यावः स्यात् कपिशो धूम्रधूमलौ कृष्णलोहिते कडारः कपिलः पिङ्गपिशङ्गौ कद्रुपिङ्गलौ चित्रं किर्मीरकल्माषशबलैताश्च कर्पूरे
गुणे शुक्लादयः पुंसि गुणिलिङ्गास्तु तद्वती इति धीवर्गः। अथ शब्दादिवर्गः। ब्राह्मी तु भारती भाषा गीर्वाग्वाणी सरस्वती व्याहार उक्तिर्लपितम् भाषितं वचनं वचः अपभ्रंशोपशब्दः स्यात् शास्त्रे शब्दस्तु वाचकः तिङ्सुबन्तचयो वाक्यम् क्रिया वा कारकान्विता श्रुतिस्त्रीवेद आम्नायः त्रयी धर्मस्तु तद्विधिः स्त्रिया मृक्सामयजुषी इति वेदास्त्रयस्त्रयी शिक्षेत्यादिश्रुतेरङ्गम् ओङ्कारप्रणवौ समौ इतिहासः पुरावृत्तम् उदात्ताद्यास्त्रयस्वराः आन्वीक्षिकी दण्डनीतिः तर्कविद्यार्थशास्त्रयोः आख्यायिकोपलब्धार्था पुराणम् पञ्चलक्षणम् प्रबन्धकल्पनाकथा प्रवह्लिका प्रहेलिका स्मृतिस्तु धर्मसंहिता समाहृतिस्तु सङ्ग्रहः समस्या तु समासार्था किंवदन्ती जनश्रुतिः वार्ता प्रवृत्तिर्वृत्तान्तः उदन्तस्यादथाह्वयः आख्याह्वे अभिधानञ्च नामधेयञ्च नाम च हूतिराकारणाह्वानम् संहूतिर्बहुभिः कृता विवादोऽप्यवहारः स्यात् उपन्यासस्तु वाङ्मुखम् उपोद्घात उदाहारः शपनं शपथः पुमान् प्रश्नो नियोगः पृच्छा च प्रतिवाक्योत्तरे समे मिथ्याभियोगोऽभ्याख्यानम् अथ मिथ्याभिशंसनम् अभिशापः प्रणादस्तु शब्दस्यादनुरागजः यशः कीर्तिः समज्ञा च स्तवस्तोत्रम् स्तुतिर्नुतिः आम्रेडितम् द्विस्त्रिरुक्तम् उच्चैर्घुष्टम् तु घोषणा काकुस्त्रियाम् विकारो यः शोकभीत्यादिभिर्ध्वनेः अवर्णाक्षेपनिर्वादपरीवादापवादवत् उपक्रोशो जुगुप्सा च कुत्सानिन्दा च गर्हणे पारुष्यमतिवादः स्यात् भर्त्सनम् त्वपकारगीः यः स निन्द उपालम्भः तत्र स्यात् परिभाषणम् तत्र त्वाक्षारणाय स्यात् आक्रोशो मैथुनम् प्रति स्यादाभाषणमालापः प्रलापोऽनर्थकम् वचः अनुलापो मुहुर्भाषा विलापः परिदेवनम् विप्रलापो विरोधोक्तिः संलापो भाषणम् मिथः सुप्रलापः सुवचनम् अपलापस्तु निह्नवः चोद्यमाक्षेपाभियोगौ शापाक्रोशौ दुरेषणा अस्त्रीचाटु चटुश्लाघा प्रेम्णा मिथ्याविकत्थनम् सन्देशवाग्वाचिकम् स्यात् वाग्भेदास्तु त्रिषूत्तरे रुशती वागकल्याणी स्यात्कल्या तु शुभात्मिका अत्यर्थमधुरम् सान्त्वम् सङ्गतम् हृदयङ्गमम् निष्ठुरम् परुषम् ग्राम्यम् अश्लीलम् सूनृतम् प्रिये सत्येथ सङ्कुलक्लिष्टे परस्परपराहते लुप्तवर्णपदम् ग्रस्तम् निरस्तम् त्वरितोदितम् अम्बूकृतम् सनिष्ठीवम् अबद्धम् स्यादनर्थकम् अनक्षरमवाच्यम् स्यात् आहतम् तु मृषार्थकम्
सोल्लुण्ठनम् तु सोत्प्रासम् भणितम् रतिकूजितम् श्राव्यम् हृद्यम् मनोहारि विस्पष्टम् प्रकटोदितम् अथम्लिष्टमविस्पष्टम् विततम् त्वनृतम् वचः सत्यम् तथ्यमृतम् सम्यक् अमूनि त्रिषु तद्वति शब्दे निनादनिनदध्वनिध्वानरवस्वनाः स्वाननिर्घोषनिर्ह्रादनादनिस्वाननिस्वनाः आरवारावसंरावविरावा अथ मर्मरः स्वनिते वस्त्रपर्णानाम् भूषणानाम् तुषिञ्जितम् निक्वाणो निक्वणः क्वाणः क्वणः क्वणनमित्यपि वीणायाः क्वणिते प्रादेः प्रक्वाणप्रक्वणादयः कोलाहलः कलकलः तिरश्चाम् वाशितम् ऋतम् स्त्रीप्रतिश्रुत्प्रतिध्वाने गीतम् गानमिमे समे इति शब्दादिवर्गः। अथ नाट्यवर्गः। निषादऋषभगान्धारषड्यमध्यमधैवताः पञ्चमश्चेत्यमी सप्त तन्त्रीकण्ठोत्थिताः स्वराः काकली तु कले सूक्ष्मे ध्वनौ तु मधुरा स्फुटे कलो मन्द्रस्तु गम्भीरे तारोत्युच्चैस्त्रयस्त्रिषु नृणामुरसि मध्यस्थः द्वाविंशतिविधो ध्वनिः समन्द्रः कण्ठमध्यस्थः तारः शिरसि गीयते समन्वितलयस्त्वेकतालो वीणा तु वल्लकी विपञ्ची सा तु तन्त्रीभिः सप्तभिः परिवादिनी ततम् वीणादिकम् वाद्यम् आनद्धम् मुरजादिकम् वंशादिकम् तु सुषिरम् कांस्यतालादिकम् घनम् चतुर्विधमिदम् वाद्यम् वादित्रातोद्यनामकम् मृदङ्गामुरजाभेदाः त्वङ्क्यालिङ्ग्योर्ध्वकास्त्रयः स्याद्यशः पटहो ढक्का भेरी स्त्रीदुन्दुभिः पुमान् आनकः पटहो स्त्री स्यात् कोणो वीणादिवादनम् वीणादण्डः प्रवालः स्यात् ककुभस्तु प्रसेवकः कोलम्बकस्तु कायोऽस्याः उपनाहो निबन्धनम् वाद्यप्रभेदाडमरुमड्डुडिण्डिमझर्झराः मर्दलः पणवोऽन्ये च नर्तकीलासिके समे विलम्बितम् द्रुतम् मध्यम् तत्त्वमोघो घनम् क्रमात् तालः कालक्रियामानम् लयः साम्यमथा स्त्रियाम् ताण्डवम् नटनम् नाट्यम् लास्यम् नृत्यम् च नर्तने तौर्यत्रिकम् नृत्यगीतवाद्यम् नाट्यमिदम् त्रयम् भ्रकुंसश्च भ्रुकुंसश्च भ्रूकुंसश्चेति नर्तकः स्त्रीवेषधारी पुरुषः नाट्योक्तौ गणिकाञ्जुका भगिनीपतिरावुत्तः भावो विद्वानथावुकः जनको युवराजस्तु कुमारो भर्तृदारकः राजा भट्टारको देवः तत्सुता भर्तृदारिका देवी कृताभिषेकायाम् इतरासु तु भट्टिनी अब्रह्मण्यमवध्योक्तौ राजश्यालस्तु राष्ट्रियः अम्बामाताथ बाला स्यात् वासूरार्यस्तु मारिषः अत्तिका भगिनी ज्येष्ठा निष्ठा निर्वहणे समे हण्डे हञ्जे हलाह्वानम् नीचाम् चेटीम् सखीम् प्रति अङ्गहारोऽङ्गविक्षेपः व्यञ्जकाभिनयौ समौ
निर्वृत्ते त्वङ्गसत्त्वाभ्याम् द्वे त्रिष्वाङ्गिकसात्विके शृङ्गारवीरकरुणाद्भुतहास्य भयानकाः बीभत्सरौद्रौचरसाः शृङ्गारः शुचिरुज्ज्वलः उत्साहवर्धनो वीरः कारुण्यं करुणाघृणा कृपादयानुकम्पा स्यात् अनुक्रोशोऽप्यथो हसः हासो हास्यं च बीभत्सं विकृतं त्रिष्विदं द्वयम् विस्मयोद्भुतमाश्चर्यम् चित्रमप्यथ भैरवम् दारुणं भीषणं भीष्मम् घोरं भीमं भयानकम् भयङ्करं प्रतिभयम् रौद्रं तूग्रममीत्रिषु चतुर्दशदरस्त्रासः भीतिर्भीः साध्वसंभयम् विकारो मानसो भावः अनुभावो भावबोधकः गर्वोऽभिमानोऽहङ्कारः मानश्चित्तसमुन्नतिः दर्पोऽवलेपोऽवष्टम्भः चित्तोद्रेकस्मयो मदः अनादरः परिभवः परीभावस्तिरस्क्रिया रीढावमाननावज्ञावहेलनमसूक्षणम् मन्दाक्षं ह्रीस्त्रपाव्रीडा लज्जासापत्रपान्यतः क्षान्तिस्तितिक्षाभिध्यातु परस्य विषये स्पृहा अक्षान्तिरीर्ष्यासूयातु दोषारोपो गुणेष्वपि वैरं विरोधो विद्वेषः मन्युषो कौतुषुक्स्त्रियाम् पश्चात्तापोऽनुतापश्च विप्रतीसार इत्यपि कोपक्रोधामर्षरोषप्रतिघारुक्रुधौ स्त्रियौ शुचौ तु चरिते शीलम् उन्मादश्चित्तविभ्रमः प्रेमानाप्रियताहार्दम् प्रेमस्नेहोऽथ दोहदम् इच्छाकाङ्क्षा स्पृहेहातृट् वाञ्छालिप्सा मनोरथः कामोऽभिलाषस्तर्षश्च सोऽत्यर्थं लालसाद्वयोः उपाधिर्नाधर्मचिन्ता पुंस्याधिर्मानसी व्यथा स्याच्चिन्ता स्मृतिराध्यानम् उत्कण्ठोत्कलिके समे उत्साहोऽध्यवसाय स्यात् सवीर्यमतिशक्तिभाक् कपटोऽस्त्रीव्याजदम्भः उपधयश्छद्मकैतवे कुसृतिर्निकृतिः शाठ्यम् प्रमादोऽनवधानता कौतूहलं कौतुकञ्च कुतुकञ्च कुतूहलम् स्त्रीणां विलासबिम्बोकविभ्रमाललितं तथा हेलालीलेत्यमीहावाः क्रियाशृङ्गारभावजाः द्रवकेलिपरीहासाः क्रीडालीला च नर्म च व्याजोपदेशो लक्ष्यञ्च क्रीडाखेला च कूर्दनम् घर्मो निदाघस्वेदः स्यात् प्रलयो नष्टचेष्टता अवहित्थाकारगुप्तिः समौ संवेगसम्भ्रमौ स्यादाच्छुरितकं हासः सोत्प्रासः समनाक्स्मितम् मध्यमः स्यात् विहसितम् रोमाञ्चो रोमहर्षणम् क्रन्दितं रुदितं कृष्टम् जृम्भस्तु त्रिषु जृम्भणम् विप्रलम्भो विसंवादः रिङ्गणं स्खलनं समे स्यान्निद्राशयनं स्वापः स्वप्नः संवेश इत्यपि तन्द्रीप्रमीला भ्रकुटिः भ्रुकुटिर्भ्रूकुटिस्त्रियाम् अदृष्टिः स्यादसौम्येक्ष्णी संसिद्धिप्रकृतीत्विमे स्वरूपं च स्वभावश्च निसर्गश्चाथ वेपथुः
कम्पोऽथ क्षण उद्धर्षः मह उद्धव उत्सवः इति नाट्यवर्गः। अथ पातालभोगिवर्गः। अधो भुवनपातालम् बलिसत्मरसातलम् नागलोकोऽथ कुहरम् शुशिरम् विवरम् बिलम् छिद्रम् निर्व्यथनम् रोकम् रन्ध्रम् श्वभ्रम् वपाशुषिः गर्तावटौ भुविश्वभ्रे सरन्ध्रे शुशिरम् त्रिषु अन्धकारोऽस्त्रियाम् ध्वान्तम् तमिस्रम् तिमिरम् तमः ध्वान्ते गाढेऽन्धतमसम् क्षीणेव तमसम् तमः विश्वक्सन्तमसम् नागाः काद्रवेयास्तदीश्वरः शेषोऽनन्तो वासुकिस्तो सर्पराजोऽथ गोनसे तिलित्सस्यादजगरे शयुर्वाहस इत्युभौ अलगर्दो जलव्यालः समौराजिलडुण्डुभौ मालुधानो मातुलाहिः निर्मुक्तो मुक्तकञ्चुकः सर्पः प्रिदाकुर्भुजगः भुजङ्गो हिर्भुजङ्गमः आशीविशो विषधरः चक्रे व्यालः सरीसृपः कुण्डली गूढपाच्चक्षुश्रवाः काकोदरः फणी दर्वीकरो दीर्घपृष्ठः दन्दशूको विलेशयः उरगः पन्नगो भोगी जिह्मगः पवनाशनः लेलिहानोद्विरसनः गोकर्णः कञ्चुकी तथा कुम्भीनसः फणधरः हरिर्भोगधरस्तथा अहेः शरीरम् भोगः स्यात् आशीरप्यहिदंष्ट्रिका त्रिष्वाहेयम् विशास्थ्यादि स्फटायाम् तु फणाद्वयोः समौ कञ्चुकनिर्मोकौ क्ष्वेडस्तु गरलम् विषम् पुंसि क्लीबे च काकोलकालकूटहलाहलाः सौराष्ट्रिकः शौक्लिकेयः ब्रह्मपुत्रः प्रदीपनः दारदो वत्सनाभश्च विषभेदा अमीनव विषवैद्यो जाङ्गुलिकः व्यालग्राह्यहितुण्डिकः इति पातालभोगिवर्गः। अथ नरकवर्गः। स्यान्नारकस्तु नरकः निरयो दुर्गतिस्त्रियाम् तद्भेदास्तपनावीचिमहारौरवरौरवाः सङ्घातः कालसूत्रम् चेत्याद्याः सत्त्वास्तु नारकाः प्रेता वैतरणी सिन्धुः स्यादलक्ष्मीस्तु निर्ऋतिः विष्टिराजोः कारणातु यातना तीव्रवेदना पीडा बाधा व्यथा दुःखम् आमनस्यम् प्रसूतिजम् स्यात्कष्टम् कृच्छ्रमाभीलम् त्रिष्वेषाम् भेद्यगामि यत् इति नरकवर्गः। अथ वारिवर्गः। समुद्रोद्भिरकूपारः पारावारः सरित्पतिः उदन्वानुदधिः सिन्धुः सरस्वान् सागरोर्नवः रत्नाकरो जलनिधिः यादः पतिरपाम् पतिः तस्य प्रभेदाः क्षीरोदः लवणोदस्तथा परे आपस्त्रीभूम्निवार्वारि सलिलम् कमलम् जलम् पयः कीलालममृतम् जीवनम् भुवनम् वनम् कबन्धमुदकम् पाथः पुष्करम् सर्वतोमुखम् अम्भोर्नस्तोयपानीयनीरक्षीराम्बुशम्बरम् मेघपुष्पम् घनरसः त्रिषु द्वे आप्यमम्मयम् भङ्गस्तरङ्ग ऊर्मिर्वा स्त्रियाम् वीचिरथोर्मिषु
महत्सूल्लोलकल्लोलौ स्यादावर्तोऽम्भसाम् भ्रमः पृशन्ति बिन्दुपृशताः पुमांसो विप्रुषस्त्रियाम् चक्राणि पुटभेदाः स्युः भ्रमाश्च जलनिर्गमाः कूलम् रोधश्च तीरम् च प्रतीरम् च तटम् त्रिषु पारावारे परार्वाची तीरे पात्रम् तदन्तरम् द्वीपोस्त्रियामन्तरीपम् यदन्तर्वारिणस्तटम् तोयोत्थितम् तत्पुलिनम् सैकतम् सिकतामयम् निषद्वरस्तु जम्बालः पङ्कोस्त्रीषादकर्दमौ जलोच्छ्वासाः परीवाहाः कूपकास्तु विदारकाः नाव्यम् त्रिलिङ्गम् नौतार्ये स्त्रियाम् नौस्तरणिस्तरिः उडुपम् तु प्लवः कोलः स्रोतोऽम्बुसरणम् स्वतः आतरस्तरपण्यम् स्यात् द्रोणीकाष्ठाम्बुवाहिनी सांयात्रिकः पोतवणिक् कर्णधारस्तु नाविकः नियामकाः पोतवाहाः कूपको गुणवृक्षकः नौकादण्डः क्षेपणी स्यात् अरित्रम् केनिपातकः अभ्रिस्त्रीकाष्ठकुद्दालः सेकपात्रम् तु सेचनम् क्लीबेऽर्धनावम् नावोर्धेतीतनौकेति नु त्रिष्वागाधात् प्रसन्नोच्छः कलुषो नच्छ आविलः निम्नम् गभीरम् गम्भीरम् उत्तानम् तद्विपर्यये अगाधमतलस्पर्शे कैवर्ते दाशधीवरौ आनायः पुंसि जालम् स्यात् षणसूत्रम् पवित्रकम् मत्स्याधानी कुवेणी स्यात् बडिशम् मत्स्यवेधनम् पृथुरो माझषो मत्स्यः मीनो वैसारिणोऽण्डजः विसारः शकुली चाथ गडकः शकुलार्भकः सहस्रदंष्ट्रः पाठीनः उलूपी शिशुकः समौ नलमीनश्चिलिचिमः प्रोष्ठीतु शफरीद्वयोः क्षुद्राण्डमत्स्यसङ्घातः पोताधानमथो झषाः रोहितो मद्गुरशालः राजीवः शकुलस्तिमिः तिमिङ्गिलादयश्चाथ यादांसि जलजन्तवः तद्भेदाः शिशुमारोऽत्र शङ्कवो मकरादयः स्यात्कुलीरः कर्कटकः कूर्मेकमठकच्छपौ ग्राहो वहारो नक्रस्तु कुम्भीरोऽथ महीलता गण्डूपदः किञ्चुलकः निहाका गोधिका समे रक्तपातु जलौकायाम् स्त्रियाम् भूम्नि जलौकसः मुक्ता स्फोटस्त्रियाम् शुक्तिः शङ्खः स्यात् कम्बुरस्त्रियौ क्षुद्रशङ्खाः शङ्खनखाः शम्बूका जलशुक्तयः भेके मण्डूकवर्षाभूषालूरप्लवदर्दुराः शिली गण्डूपदी भेकी वर्षाभ्भुवि कमठी डुलिः मद्गुरस्य प्रिया शृङ्गी दुर्नामा दीर्घकोशिका जलाशयो जलाधारः तत्रागाधजलो ह्रदः आहावस्तु निपानम् स्यात् उपकूपजलाशये पुंस्येवान्धुः प्रहिः कूपः उदपानम् तु पुंसि वा नेमिस्त्रिकास्य वीनाहः मुखबन्धनमस्य यत् पुष्करिण्याम् तु खातम् स्यात् अखातम् देवखातकम् पद्माकरस्तडाकोऽस्त्री कासारः सरसीसरः वेशन्तः पल्वलम् चाल्पसरो वापीतु दीर्घिका खेयन्तु परिघाधारः
त्वम्भसां यत्र धारणम् स्यादालवालमावालमावापोऽथ नदी सरिते तरङ्गिणी शैवलिनी तटिनी ह्रादिनी धुनी स्रोतस्वती द्वीपवती स्रवन्ती निम्नगापगा कूलङ्कषा निर्झरिणी रोधोवक्रा सरस्वती गंगा विष्णुपदी जह्नुतनया सुरनिम्नगा भागीरथी त्रिपथगा त्रिस्रोता भीष्मसूरपी कालिंदी सूर्यतनया यमुना शमनस्वसा रेवा तु नर्मदा सोमोद्भवा मे कलकन्यका करतो या सदा नीरा बाहुदा सैतवाहिनी शतद्रुस्तु शुतुद्रिः स्यात् विपाशा तु विपाट् स्त्रियाम् शोणो हिरण्यवाहः स्यात् कुल्याल्पा कृत्रिमा सरित् शरावती वेत्रवती चन्द्रभागा सरस्वती कावेरी सरितोऽन्याश्च सम्भेदः सिन्धुसङ्गमः द्वयोः प्रणालीपयसः पदव्याम् त्रिषु तूत्तरौ देविकायाम् सरैवाम् च भवेदा विकसारवौ सौगन्धिकम् तु कल्हारम् हल्लकम् रक्तसन्ध्यकम् स्यादुत्पलम् कुवलयम् अथ नीलाम्बुजन्म च इन्दीवरम् च नीलेऽस्मिन् सिते कुमुदकैरवे शालूकमेषाम् कन्दः स्यात् वारिपर्णी तु कुम्भिका जलनीली तु शेवालम् शैवलोऽथ कुमुद्वती कुमुदिन्याम् नलिन्याम् तु बिसिनी पद्मिनी मुखाः वापुंसि पद्मम् नलिनम् अरविन्दम् महोत्पलम् सहस्रपत्रम् कमलम् शतपत्रम् कुशेशयम् पङ्केरुहम् तामरसम् सारसम् सरसीरुहम् दिसप्रसूनराजीवपुष्कराम्भोरुहाणि च पुण्डरीकम् सिताम्भोजमथ रक्तसरोरुहे रक्तोत्पलम् कोकनदम् नालो नालमथास्त्रियाम् मृणालम् विसमब्जादिकदम्बे षण्डमस्त्रियाम् करहाटः शिफाकन्दः किञ्जल्कः केसरोस्त्रियाम् संवर्तिका नवदलम् बीजकोशो वराटकः इति वारिवर्गः उक्तम् स्वर्व्योमदिक्कालधीशब्दादिसनाट्यकम् पातालभोगिनरकम् वारिचैषाम् च सङ्गतम् इत्यमरसिंहकृतौ नामलिङ्गानुशासने स्वरादिकाण्डः प्रथमः साङ्ग एव समर्थितः।